कर्मः जायते धर्मानुष्ठानं भवति। धर्मानुष्ठानात् उपकारी उपकारकभावः उपकारी उपकारकभावः। वेदाध्ययनात् अनुष्ठाने उपयोगः अस्ति। ततः वेदाध्ययने कः उपयोगः? प्रवर्तनम् अथवा वेदाध्ययनात् कर्म ततः चित्तशुद्ध्यादिकं कृत्वा पुनः श्रवणम् इति एवं रीत्या परस्परं कार्यकारणभावः भवितुं शक्यते। यथा तत्र उक्तं तथैव अत्रापि जपातु ध्यानं ध्यानातु जपः एवम् उक्तं खलु, तथैव अत्रापि जपोत्तरं ध्यानं क्रियते चेत् ध्यानं दृढं भवति, ध्यानोत्तरं जपः क्रियते चेत् जपः दृढः भवति। यथा प्राणायामेन जपस्य दार्ढ्यं भवति तथैव अत्र। वाग्विदां वरम् इति वाग्वेदः अनादिनिधनाहेषा वागुत्सृष्टा स्वयंभुवा इत्यत्र वाक्शब्दस्य वेदे प्रयोगात् तां वाचं विदन्ति जानन्ति इति वाग्विदः तेषां मध्ये वरं श्रेष्ठम् इत्यर्थः। यद्वा वाक् व्याकरणम् अङ्गान्तराणाम् उपलक्षणं षड्विधाम् अग्रेसरम् इत्यर्थः। यद्वा गोबलिवर्धन्यायेन वाचः वेदव्यतिरिक्तानि शास्त्राणि तद्विदां वरम् इत्यर्थः। अनेन चतुर्दश विद्यास्थानवेदित्वम् उक्तम्। यद्वा गोबलिवर्धन्याय यदा गो ऋषभ उभौ स्तः गो इति कथनेनैव ऋषभस्यापि ग्रहणं भवति, तथापि तस्य पृथक् वचनं यदि क्रियते तत्र किमपि वैशिष्ट्यं बोध्यते। तथा यथा विश्वामित्र ब्राह्मणन्याये विश्वामित्रः ब्राह्मणः इत्यनेनैव संगृहीतः भवति, तथापि यदि पृथक् निर्देशः क्रियते किञ्चित् वैशिष्ट्यं बोध्यते तेन। तथा तात्पर्येण अस्य तदानीम् अर्थसङ्कोचः भवति इति खलु। गोबलिवर्धन्याय बलिवर्धशब्दस्य प्रयोगात् गोशब्देन बलिवर्धव्यतिरिक्तगोः ग्रहणम् सङ्ग्रहो भवति, तथापि किञ्चित् विशिष्टार्थः बोधनीयः इति कृत्वा तत् पृथक् उच्यते। पृथक्कथने किञ्चित् बीजं वक्तव्यं भवति तदा। सर्वाणि शास्त्राणि वेदादेव समागतानि, तथापि वाचः वेदव्यतिरिक्तानि शास्त्राणि इति कथनेन चतुर्दश विद्यास्थानवेदित्वं सिद्ध्यते। वेदानाम् इतरसकलविद्या प्रभवत्वं द्योतयितुम्। यद्वा वाक् सरस्वती तया विद्यन्ते लभ्यन्ते इति वाग्विदः सरस्वती पुत्राः मरीच्यादयः इत्यर्थः। भगवद्भक्ततया तेषां वरम् इति वाग्विदः इति लभ्यते। अनेन अभिजात्यमुक्तम्। तपस्वाध्यायनिरतमित्यनेन विद्या उक्ता, मुनिपुङ्गवम् इत्यनेन समाहितत्वम् उक्तम्। तथा च अभिजनविद्यासमुदेतं समाहितं संस्कर्तारमीप्सेत् इति आपस्तम्भोक्तम् आचार्यलक्षणम् अत्र ज्ञापितम्। किं लक्षणमस्ति आचार्यस्य? अभिजनविद्यासमुदेतं समाहितं संस्कर्तारम्। अभिजनविद्यासमुदेतं समाहितं संस्कर्तारम्। संस्कर्ता आचार्यः भवति। कस्य संस्कर्ता? शिष्यस्य संस्कर्ता आचार्यः। तर्हि अत्र संस्कारः इत्यनेन कः संस्कारः? मातापित्रोः संस्कर्तृत्वं नास्ति वा? तर्हि पुत्रस्य पुत्र्याः संस्कारं माता पिता न कुर्यात् वा? तर्हि
विधीयते वा न इति विधीयते किन्तु गुरुः विद्या मोक्षमार्गे शिष्यं नयति। संस्कर्ता इति पदमस्ति संस्कारो नाम कः? दोषाणाम् अपनयनं गुणानाम् आधानं। धर्मशास्त्रे प्रसिद्धः संस्काराः अत्र विवक्षिताः वा? आचार्यलक्षणं किम्? अतः सर्वेपि संस्काराः न विवक्षिताः। उपनयनसंस्कारम् आचार्यः ददाति इति अस्ति खलु स्मृतिः। अतः प्राधान्येन सः संस्कारः विवक्षितः भवति। संस्कारं विना नाम गुणादानं विना दोषापनयनं विना विद्योपदेशः व्यर्थः भवति। मुनयः मननशीलाः पुमांश्चासौ गौश्च पुङ्गवः श्रेष्ठः इत्यर्थः। बुधे च पुङ्गवश्रेष्ठे ऋषभे विषजाम्बरे इति विश्वकोशः। मुनिषु पुङ्गवः मुनिपुङ्गवः इति तपस्वाध्यायनिरतमित्यनेन वेदार्थश्रवणमुक्तम्। मुनिषु पुङ्गवः पुङ्गवः इत्यस्य कोऽर्थः? श्रेष्ठः। तपस्वाध्यायनिरतमित्यनेन वेदार्थश्रवणमुक्तम्। वाग्विदाम्बरमित्यनेन मननमुक्तम्। मुनिपुङ्गवः इत्यनेन निदिध्यासनमुक्तम्। नरस्य सम्बन्धी नारम् अज्ञानम् इत्यर्थः। तद्यति खण्डयति इति नारदः। दो अवखण्डने इति धातुः। तदुक्तन्नारदीये गायन्नारायणकथां सदा पापभयापहां नारदो नाशयन्नेति दृणामज्ञानजन्तमः इति। यद्वा नरति सद्गतिं प्रापयति इति नरः परमात्मा। दृणये इति धातोः पचाद्यच् नरति इति नरः प्रोक्तः परमात्मा सनातनः इति। नरः एव नारः तं ददाति उपदिशति इति नारदः तं नारदम् इति। एवम् आचार्यलक्षणपूर्तिमुक्त्वा अधिचारित्वप्रदर्शनाय शिष्यलक्षणमाह तपस्वी इत्यादिना। तपः अस्य अस्ति इति तपस्वी। प्राशस्यार्थे मतुप्रत्ययः। मतुवर्थीयो विनिप्रत्ययः इति प्रशस्ततपस्कः इत्यर्थः। यद्वा तपः न्यासः तस्मात् न्यासमेषां तपसाम् अतिरिक्तमाहुः इति श्रुतिः। न्यासः नाम प्रणिपातरूप न्यासः नाम प्रणिधानम् इति। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया इत्याद्युक्तानि प्रणिपातपुरस्सरानि अत्र दर्शितानि इति। वल्मीकस्य अपत्यं वाल्मीकिः। ननु असौ कथं वल्मीकापत्यम् यतो हि भृगुपुत्र एव प्रतीयते इति। तथा च श्रीविष्णुपुराणे वृक्षो भूर्भार्गवस्तस्मात् वाल्मीकिर्यो विधीयते इति। तथा च अन्यत्र प्रचेतसोपत्यत्वम् अभिधीयते। चक्रे प्रचेतसः पुत्रो तं ब्रह्माप्यन्वमन्यत इति। वेदः प्राचेतसादासीत् इति च प्रसिद्धम्। तथा च कथमस्य वल्मीकापत्यत्वम् इति चेत् निश्चलतरतपोविशेषेण अस्य वल्मीकावृत्तौ जातायां प्रचेतसा वरुणेन कृतनिरन्तरवर्षेण प्रादुर्भावः अभूदिति। भृगुपुत्रस्यैव अस्य वल्मीकापत्यत्वं तथा प्रचेतोपत्यत्वं च सङ्गच्छते इति। वस्तुतः अपत्यत्वं मुख्यं नास्ति। तदानीमपि तादृशप्रत्ययः भवति। ननु कथं तत् प्रभवत्वमात्रेण तदपत्यत्वम् इति चेत् गोणीपुत्रः
कलशीपुत्रः इत्यादि व्यवहारस्य प्रभवत्वेऽपि बहुलमुपलब्धेः तथा च ब्रह्मवैवर्ते इदमुक्तम् अथा ब्रह्मवैवर्ते तम् वैयाकरणाः न सन्ति वा तत्र? सन्ति। वैयाकरणेषु अस्ति कोणीपुत्र इति आगतं वा न वा? कोणीपुत्र नाम कः वदतु? सा वदतु। तत्रापि अस्ति गोणीपुत्र इति आगतं वा न वा? कः गोणीपुत्रः? अथा ब्रवीत् महातेज ब्रह्मालोकपितामहः वल्मीकप्रभवो यस्मात् तस्माद् वाल्मीकिरित्यसौ इति। सत्स्वपि नामान्तरेषु वाल्मीकिशब्देन अभिधानं ज्ञानाङ्गशमदमादि उपेतत्वस्फुरणाय परिपप्रच्छ परिविशेषेण पृष्टवान् कोऽन्वस्मिन् इत्यादि वक्ष्यमाणमिति शेषः। तपः इति भिन्नं पदं वा ब्रह्मवाचि नारदं ब्रह्म परिपप्रच्छ इति अर्थः। अतः न द्विकर्मकत्वहानिः इति। परिपप्रच्छ इत्यत्र परोक्षे लिट् स्वविनयव्यञ्जनाय प्रथमपुरुषनिर्देशः। ईश्वरः सर्वभूतानां हृद्देशे अर्जुनस्तिष्ठति इतिवत्। अर्जुनस्तिष्ठति, अर्जुन इति सम्बोधनं। अर्जुन तिष्ठति इतिवत्। अनेन गुरूपासना विषया आथर्वणिकी श्रुतिः उपसंबृह्यते। तथा च इत्थं श्रूयते परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्त्यः कृतः कृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्पाणिश्रोत्रियं ब्रह्मनिष्ठम्। तस्मै स विद्वान् उपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां तत्त्वतो ब्रह्मविद्याम् इति। अत्र परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् इति श्रुतिरर्थः इति श्रुतेः अर्थः तपस्वी शब्देन दर्शितः। अग्रे सम्यक् प्रशान्तचित्ताय शमान्विताय इति श्रुतेरर्थः वाल्मीकि शब्देन उक्तः। कथम् इति किञ्चित् वर्णयितुं शक्यते? परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् इति श्रुतेरर्थः तपस्वी इति शब्देन उक्तः। प्रशस्ततपस्कः इति तपस्वी शब्दस्य अर्थः। तया श्रुत्या तपः वर्णितम् इति वा? उपासनादिना। इदानीं तपः अस्ति इत्यत्र कः अर्थः विवक्षितः तपःशब्देन? पूर्वोक्ताः सर्वे अर्थाः सङ्गृह्यन्ते वा? प्रशस्ततपस्कः इत्येकः अर्थः उक्तः। तदेव प्रशस्ततपस्कः इत्यत्रापि तपः। तपःशब्दस्य बहवः अर्थाः उक्ताः। पूर्वोक्तं सर्वं सङ्गृहीतं। के चान्द्रायणादिः उक्तः? चान्द्रायणादिः योगः प्रणिधानं। न्यासः इत्युक्ते प्रणिधानम् इत्यर्थः। तपः इत्युक्ते न्यासः। न्यासः इत्युक्ते प्रणिधानम्। प्रणिधानम् इत्युक्ते पूर्वमपि प्रणिधानम् इत्युक्तं। तत्र उपसक्तिः प्रदर्शिता। उपसक्तिः। उपसक्तिः तद्विति प्रणिपातेन इति। किन्तु तयोः वैलक्षण्यमस्ति। प्रणिधानमित्यनेन मनः प्रणिधानम्। एकत्र मनसः स्थापनम् एकस्मिन् विषये तत् खलु विवक्षितम्। निधिध्यासनम् इति वा? तदेव उक्तम्। एतत्तु तया श्रुत्या उक्तं वा?
श्रुतिः परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमाया निर्वेदमायादित्यस्ति तथा तत्रैव तात्पर्यम् कर्मचितान् लोकान् परीक्ष्य निर्वेदमायाम् इत्युक्ते अत्र किमपि नास्ति इति कृत्वा वैराग्यं सम्पादयेत् इति उच्यते वाग्विदां इति श्रुतेरर्थः वाग्विदां इत्यनेन विद्वान् इति श्रुतेरर्थः उक्तः मुनिपुङ्गवः इत्यनेन ब्रह्मनिष्ठशब्दार्थः उक्तः नारदः इत्यनेन गुरुशब्दार्थः दर्शितः गुकारस्त्वन्धकारस्य ऋकारस्तन्निरोधकः अन्धकारनिरोधित्वात् गुरुरित्यभिधीयते इति परिपप्रच्छ इत्यनेन नारद शब्दस्य कां व्युत्पत्तिमादाय उच्यते इदानीं गुरुशब्दस्य अन्धकारविनाशित्वादिति अर्थः भवति तर्हि अत्र नारदशब्देन का व्युत्पत्तिः आवश्यकी तत्र अन्धकारविनाशित्वम् इत्यर्थः भवति तर्हि तत् समानार्थः अत्र नरसम्बन्धी नारम् अज्ञानम् इत्यर्थः तद्यति खण्डयति इति नारदः नारायण शब्दव्युत्पत्त्यवसरे नारशब्दस्य जलमित्यर्थः स्वीकृतः आपो नारा इति परन्तु सः प्राथमिकः अर्थः द्वितीयार्थः तथा नास्ति तत्र बहवः अर्थाः स्वीकृताः नारद इति निरूपणावसरे एतन्न स्वीकृतं तावत् नराणां सम्बन्धी नारम् अज्ञानं तद्यति खण्डयति इति नारद तदानीम् अन्धकारविनाशत्वं पुराणेषु नारदः प्रसिद्धः सर्वेषां प्रसिद्धभक्तानां प्रह्लाद प्रचेतसः सर्वेषाम् उपदेशः नारदेन कृतमस्ति एव अतः गुरुः इति गुरुः एव ध्रुवस्य गायन्नारायणकथामिति अस्ति खलु पुनः श्रावयतु गायन्नारायणकथां सदा पापभयापहां नारदो नाशयन्नेति दृढामज्ञानजन्तमः अतः सर्वेषामपि लोकानाम् अज्ञानम् अपहरति कथम् इत्युक्ते नारायण नारायण इति गायति अतः सर्वेषामपि गुरुः अस्मिन् श्लोके ब्रह्मपदवाच्य तपःशब्दप्रयोगात् देवतानमस्काररूपं मङ्गलम् आचरितम् अत्र वाल्मीकिनारदयोः स्वरूपकथनेन गुरुशिष्याभ्यां कथं भवितव्यम् इति द्योत्यते वाल्मीकिः नारदं पृच्छति अस्मिन् लोके सर्वकल्याणगुणसम्पन्नः कः वर्तते इति कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् कोजितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधन्नरम् एतच्छ्रुत्वा नारदः अग्रे कथयति बहवो दुर्लभाश्चैव एत्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा त्वैर्युक्तः श्रूयतान् नरः इति इतः परं सकलकल्याणगुणान् कीर्तयति श्रीरामचन्द्रस्य क्रमेण एकैकं विशेषणं विव्रियते इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी तत्र प्रथमं विशेषणं
इक्ष्वाकुवंशप्रभवः इति। इक्ष्वाकुर्हि पुरा चिरं हरिमाराध्य तन्मूर्तिविशेषं रङ्गनाथम् अलभत इति पौराणिकी कथा। तस्य वंशे अवतीर्णः इति प्रभवति अस्मादिति प्रभवः उत्पत्तिस्थानम् इत्यर्थः। इक्ष्वाकुवंशः प्रभवः यस्य सः इक्ष्वाकुवंशप्रभवः इति। अग्रिमं विशेषणं राम इति। रमयति सर्वान् गुणैः इति रामः, अथवा रमन्ते अस्मिन् सर्वे इति रामः। तदुक्तम् अगस्त्यसंहितायां। रमन्ते योगिनो नन्ते सत्यानन्दे चिदात्मनि इति रामपदेनासौ परब्रह्मा विधीयते इति। एषः रामः पामरैरपि जनैः विदितः इत्यत आह जनैः श्रुतः इति। श्रुतः अवधृतः निर्णीतः इति। कथम् अवधृतः निर्णीतः इति चेत् नारायणभावेन अवधृतः निर्णीतः अयं रामः। कथं नारायणभावेन अवधृतः निर्णीतः इति चेत् उच्यते ताटकीयवध विश्वामित्र अध्वरत्राण अहल्याशापविमोक्ष हरधनुर्भंग परशुराम निग्रह सप्ततालिवेध वालिवध सिन्धुबन्ध प्रभृतिभिः अवधारित नारायणभावः एषः रामः इति। नियतात्मा नियतः आत्मा यस्य सः नियतात्मा इति। अत्र आत्मशब्दस्य स्वभावः इत्यर्थः। तस्मात् नियतस्वभावः निर्विकारः इत्यर्थः। महावीर्यः अचिन्त्य विचित्र विविधशक्तिकः इत्यर्थः। श्रूयते च परास्य शक्तिर्विविधेव श्रूयते स्वाभाविकी ज्ञान बलक्रिया च इति। महन्ति वीर्याणि यस्य सः महावीर्यः। अत्र वीर्यशब्देन शक्तिः विवक्षितः। महत्वञ्च दोष उपाधि अवति सम अतिशयरहितत्वम् इति। दोषरहितत्वं समरहितत्वम् अतिशयरहितत्वम् उपाधिरहितत्वम् अवतिरहितत्वम् इति। अस्य श्रीरामस्य दोषो नास्ति उपाधिर्नास्ति अवतिर्नास्ति समो नास्ति अतिशयः नास्ति इति। उपाधिर्नास्ति इति कथं? शरीरं गृहीतवान् खलु, शरीरोपोपाधिः अस्ति वा न? तत् कर्म यथा अस्माभिः पूर्वसञ्चितकर्मणा इदं शरीरं धार्यते तथा श्रीरामचन्द्रः तदीयकर्मवशात् शरीरं न गृह्णाति। तर्हि किमीयकर्मवशात्? जीवीयकर्मवशात् इति वक्तव्यं। धार्मिकानां पुण्यवशात् एषः शरीरं गृहीतवान्, तथा कर्मसम्बन्धः अस्ति तस्यैव नास्ति। उपाधित्वं तु आयाति खलु। कुतः नास्ति? तत्कृतकर्मणः पुण्यरूपं फलं वा पापरूपं फलं वा नास्ति न, परन्तु कर्मेव नास्ति कर्मेव नास्ति तर्हि फलविषये किमर्थं? कर्म आचरति किन्तु तेन पुण्यं वा पापं वा भवति। तथा उपाधित्वमिदानीम् अस्य नास्ति इति वक्तव्यं। कुतः नास्ति? उपाधित्वं नाम किं? परिच्छेदतत्त्वं। परिच्छेदं करोति यत् तत् उपाधिः इत्युच्यते। प्रकृते एतत् शरीरं गृहीत्वापि तस्य परमात्मना शक्तेः परिच्छेदो न जातः। मानुषशरीरे स्थित्वापि सः अमानुषं किं कार्यं साधितवान्? कार्यं करोमि अहं तत् शरीरवर्धनार्थं मम कृते नास्ति इति मनसि विधानं तदेव परिच्छेदः नास्ति। अन्येषां सर्वेषां किं भवति? शरीरग्रहणेन तदीय नाम वस्तुतः आत्मनः यत् सामर्थ्यं तस्य सामर्थ्यस्य प्रकटीकरणयोग्यता हीयते। अन्यत्र सर्वत्र तथैव खलु अस्ति। उपाधिः
इत्युक्ते परिच्छेदं करोति। परन्तु अत्र तु सः शरीरं गृहीत्वापि स्वीयसामर्थ्यम् अमानुषमपि सामर्थ्यं प्रकटीकर्तुं समर्थः अस्ति। प्रकटीकृतवान् इदानीम् उक्तानि खलु कार्याणि मनुष्यैः कर्तुम् अशक्यानि कार्याणि साधितवान्। अतः यद्यपि सः शरीरं प्राप्तवान् तथापि तत् शरीरं परिच्छेदकं नास्ति। अतः परिच्छेदकत्वरूपम् उपाधित्वं तस्य नास्ति। शरीरमस्ति चेत् भवत्येव। तदेव शरीरमस्ति चेदपि तस्य सामर्थ्यपरिच्छेदकत्वरूपम् उपाधित्वम्। इत्युक्ते अत्रैव आगतम् सः तस्य अज्ञानावरणं नास्ति, पारमार्थिकदृष्ट्या परिच्छेदकमपि किमपि नास्ति इति कृत्वा उपाधिं नास्ति। अग्रिमं विशेषणं द्युतिमान् इति अतिशयप्रकाशवान् इति अतिशायने मधुप्रत्ययः भूमनिन्दाप्रशंसासु नित्ययोगेतिशायने संसर्गोऽस्ति विवक्षायां भवन्ति मतुबादयः इति। अग्रिमं विशेषणं धृतिमान् इति धृतिः विदारणं प्रशासनाधीनलोकः इत्यर्थः। वशी गुणवशीकृत सर्वजनः इति अर्थो वा अथवा जितेन्द्रियः ऋषिकेशः इति वा। अग्रे बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहु श्रीमान् विपुलांसो महाबाहु कम्बुग्रीवो महाहनुः इति। बुद्धिमान् प्रशस्तधीः इत्यर्थः। प्राशस्त्यं च शुश्रूषं श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहार्थविज्ञानं तत्त्वज्ञानं च धीर्गुणाः इति उक्तगुणविशिष्टत्वम् इत्यर्थः। नीतिमान् नीतिशब्देन मर्यादा इति उच्यते, अतः मर्यादावान् इति। प्रशस्तनीतिः अस्य अस्ति इति नीतिमान्, अथवा प्रकृष्टनीतिः अस्य अस्ति इति नीतिमान्। वाग्मी शोभना वाक् अस्य अस्ति इति वाग्मी इति। श्रीमान् अतिशायिनी श्रीः अस्य अस्ति इति श्रीमान्। ऋचस्सामानि यजूगुंषि साहि श्रीरमृतां सताम् इति वचनम्। अमृता सताम् इति। कोऽर्थः? सतां ऋग्वेदादयः एव श्रीः, ऋग्वेदादि ज्ञानमेव श्रीः। कीदृशी श्रीः? सम्पत्। कीदृशी श्रीः? तत्रैव अमृता श्री। सा हि सताम् अमृता श्रीः। श्रीः लोके प्रसिद्धा, परन्तु लोके प्रसिद्धा श्रीः विनाशसहिता। एषा तु अमृता श्रीः। अतः अस्य श्रीरामस्य ऋग्वेदादि रूप श्रीसम्पत्तिः अस्ति इति। एवं शत्रुनिबर्हणः शत्रून् निबर्हति, दमयति, नाशयति इति शत्रुनिबर्हणः। निबर्हति इति वा? इतः परं श्रीरामचन्द्रस्य सर्वाङ्गसुन्दरविग्रहं दर्शयति। तत्र प्रथमं विशेषणं विपुलांसः इति। उन्नतस्कन्धः इत्यर्थः। उन्नतस्कन्धत्वं च महापुरुषलक्षणम् इति। इदमुक्तं सामुद्रिकशास्त्रे। कक्षः कुक्षश्च वक्षश्च ग्राणस्कन्धो ललाटिका सर्वभूतेषु निर्दिष्टम् उन्नतास्तु सुखप्रदाः इति। अग्रिमं विशेषणं
महाबाहुः इति महान्तः बाहुः यस्य सः महा एकवचनं बाहु इति द्विवचनं वा बाहु इति द्विवचनं खलु महान्तः बाहुः यस्य महान्तो बाहुः यस्य सः महाबाहुः इति अनेन वृत्तपीवरबाहुः इति यतो हि आजानुबाहुः इत्यनेन आयत्वविशेषणम् अग्रे वक्ष्यते इदमपि उक्तम् आजानुलम्बिनो बाहुः वृत्तपीनौ महेश्वरः इति कम्बुग्रीवः शङ्खतुल्यकण्ठः इत्यर्थः कम्बुग्रीवश्च नृपतिः लम्बकर्णो अतिभूषणः इत्युक्तम् महाहनुः महत्यौ हनु यस्य सः महाहनुः इति हनुः नाम कपोल उपरिभागः इत्यर्थः महोरस्कः महान् विशालम् उरः यस्य सः महत् विशालम् उरः यस्य सः महोरस्कः इत्यर्थः स्थिरं विशालं कठिनम् उन्नतं मांसलं समम् स्थिरं विशालं कठिनम् उन्नतं मांसलं समं वक्षो यस्य महीपालस्तत्समो वा भवेन्नरः इत्युक्तम् अग्रिमं विशेषणं महेश्वासः इति महान् विश्वासः धनुः यस्य सः महेश्वासः इति गूढजत्रुः गूढे मांसलत्वेन अप्रकाशे जत्रुनि नाम अंसद्वय सन्दिगत अस्थीनि यस्य सः गूढजत्रुः इति अग्रिमं विशेषणम् अरिन्दमः इति दमयति इति अरिन्दमः अत्र अरीन् इत्यनेन न केवलं शत्रून् अपि तु पाप्मानमपि दमयति इत्यर्थः आजानुबाहुः जानुः नाम ऊरुपर्वः तत्पर्यन्तं विलम्बितः बाहुः जानुपर्यन्तं विलम्बितबाहुः यस्य सः आजानुबाहुः इति सुशिरः सुष्ठु समं चक्राकारं सुशिरः सुष्ठु समं वृत्तं चक्राकारं शिरः यस्य सः यस्य सः किं भवति सुशिरः वेधाः इत्यर्थः सुशिराः इति समवृत्तशिरश्चैव छत्राकारशिरस्तथा एकछत्रां महीन् भुङ्क्ते दीर्घमायुश्च जीवति इत्युक्तम् एवम् अग्रिमं विशेषणं सुललाटः इति अनेन ललाटसौष्ठवम् उक्तम् इदमप्युक्तम् अर्धचन्द्रनिभं तुङ्गं ललाटं यस्य स प्रभुः इति अग्रे च समसमविभक्ताङ्गस्निग्धवर्णः प्रतापवान् इति तत्र समः नाम नातिह्रस्वः नातिदीर्घः इति षण्णवत्यङ्गुलच्छ्रायो सार्वभौमो भवेन् नृपः इति इत्येवं श्रीरामचन्द्रस्य विशेषणानि श्रीनारदः वाल्मीकिनम् उक्तवान् रामचन्द्रस्य गुणसङ्कीर्तनेन मङ्गलं सम्पत्